ॐ गणानां त्वा गणपतिगुं हवामहे कविं कवीनामुपमश्रवस्तमं ज्येष्ठराजं ब्रह्मणस्पतः न शृण्वन्नोतिभिः सीदसादनम् ॐ श्रीमहागणपतये नमः। सरस्वत्यै नमो नित्यं भद्रकाल्यै नमो नमः। वेदान्त विद्यास्थानेभ्य एव च ॐ नमः प्रणवार्थाय शुद्धज्ञानैकमूर्तये निर्मलाय प्रशान्ताय दक्षिणामूर्तये नमः। नारायणं नमस्कृत्य नरं चैव नरोत्तमं देवीं सरस्वतीं व्यासं ततो जयमुदीरये। पाराशर्यवचः सरोजममलं गीतार्थगन्धोत्कटं नानाख्यानककेसरं हरिकथा सम्बोधना बोधितम् लोके सज्जन षट्पदैरहरहः पेपीयमानं मुदा भूयात् भारत पंकजं कलिमल प्रध्वंसि न श्रेयसे। धर्मशास्त्रमिदं पुण्यम् अर्थशास्त्रमिदं परं मोक्षशास्त्रमिदं प्रोक्तम् व्यासेनामितबुद्धिना भारतं सर्वशास्त्राणाम् उत्तमं भरतर्षभ सम्प्रत्याचक्षते चेदम् तथा श्रोष्यन्ति चापरे. Pranams to the Lord. Pranams to all the Mahatmas in tonight's Mahabharat session. We are still in the first parva, but in the next chapter that we have started, which we have completed 288 verses. So hopefully we can complete the chapter with His grace today. We are not sure. Let us see how much we can do. Okay, so without wasting any time, let's have the volunteers first. Okay, Lalitama. Okay. So we start from 289. अतः परं प्रवक्ष्यामि. You're not audible at all. अतः परं प्रवक्ष्यामि. Okay. सौप्तिकं पर्वदारुणम् सौप्तिकं पर्वदारुणम् भग्नोरुयत्र राजानम् भग्नोरुयत्र राजानम् दुर्योधनममर्षणम् दुर्योधनममर्षणम् आपायतेषु पार्थेषु. अपयातेषु पार्थेषु. Or did I say apaya? Okay. अपयातेषु पार्थेषु अपयातेषु पार्थेषु त्रयस्तेऽध्याययूरथाः. त्रयस्तेऽभ्ययायुरथाः. त्रयस्तेऽध्याय. त्रयस्तेऽभ्याययुरथाः. कृतकर्मा कृपो द्रौणिः. कृतवर्मा कृपो द्रौणिः. दाढ्याह्नेरुधिरक्षितम्. सायाह्नेरुधिरक्षितम्. अतः परं प्रवक्ष्यामि सौपिकं पर्वदारुणम् भग्नोरुयत्र राजानां दुर्योधनममर्षणम् अपयातेषु पार्थेषु
त्रयस्तेभ्याययूरथाः कृतवर्मा कृपो द्रोणिः सायह्नेरुधिरक्षितम् Hmm. So now the next parva is starting. So underline the name. I shall now describe the contents of the terrible 10th parva name, Sauptika. So we underline only that much, Sauptika. On the departure of the Pandavas, the great Ka warrior Kritakarma, Krupa, and the son of Drona, Ashwathama, came in the evening to the place where Duryodhana was lying with the broken thigh. अतः परं प्रवक्ष्यामि सौप्तिकं पर्वदारुणम् भग्नोरुयत्र राजानं दुर्योधनममर्षणम् अपयातेषु पार्थेषु त्रयस्तेभ्याययूरथाः कृतकर्मा कृपो द्रोणिः साह्यान्धेरुधिरक्षितम्. So if you are not losing the track, we are in this second chapter where what is the content of all Paravas is going on. Till 9 Parva, we have seen all the details of what each Parva has, and then it would end with how many chapters are there and how many verses are there. So we underline only the name of the Parva and the number of chapters and number of shlokas into it. And Sajiv ji is doing Excel file for us, but I hope individually everybody is also noting down the when the numbers would come and in which Parva, how many chapters. समेत्य ददृशुर्भूमौ समेत्य तदृशुर्भूमौ पतितं रणमूर्धनि पतितं रणमूर्धनि प्रतिजज्ञे दृढक्रोधः प्रतिजज्ञे दृढक्रोधः द्रौणेर्यत्र महारथः द्रोणिर्यत्र महारथः समेत्य तदृशुर्भूमौ पतितौ रणमूर्धनि प्रतिजज्ञे दृढक्रोधः द्रोणिर्यत्र महारथः. They saw King Duryodhana lying on the ground, his thighs broken, and his body covered with blood. The great Kar warrior, fearfully angry, son of Drona, vowed, and I'll read the next meaning. I will not take off my armor without killing all the Panchalas with Dhrishtadyumna and the Pandavas with their allies. But we will see that verse. Sametya dadrushur bhumau patitam ranamurdhani pratijatne dridhat krodhaha द्रौणेर्यत्र महारथः अहत्वा सर्व पंचालान् अहत्वा सर्वपञ्चालान् धृष्टद्युम्न पुरोगमान् धृष्टद्युम्न पुरोगमान् पाण्डवांश सहामात्यान् पाण्डवाश्च सहामात्यान् न विमोक्ष्यामि दंशन न विमोक्ष्यामि दंशनम् अहत्वा सर्वपञ्चालान् धृष्टद्युम्न पुरोगमान् पाण्डवांशसहामात्यान् न विमोक्ष्यामि दंशनम्. So that is the vow taken, that he's going to kill everybody. अहत्वा सर्वपञ्चालान् धृष्टद्युम्न पुरोगमान् पाण्डवांश्च सहामात्यान् न विमोक्ष्यामि दंशन. Yet, so we will do some 5, 6 together. Let's go till 297. Then we will have the flow of the meaning. यत्रैव मुक्त्वा राजानम् यत्रैव मुक्त्वा राजानम् अपक्रम्य त्रयो रथः अपक्रम्य त्रयो अपक्रम् रथ. So अपक्रम्य त्रयो, there also will be a dvitva. अपक्रम्यो अपक्रम्य त्रयो रथाः अपक्रम्य त्रयो dvitva. अपक्रम्योत्रयो रथाः Kramyo is not there. Kramya, is there. That's why dvitva is there. Apakramya trayo अपक्रम्यत्रयो रथाः. Correct.
सूर्यास्तमनवेलायाम् सूर्यास्तमनवेलायाम् आसेदुस्ते महद्वनम् आसेदुस्ते महद्वनम् न्यग्रोधस्यात्थ महतः न्यग्राधस्याथ महतः न्यग्रोध न्यग्रो न्यग्रोधस्याथ महतः न्यः यत्राधस्ताव्यवस्थिताः यत्र धस्ता व्यवस्थिताः ततः काकान् बहून् रात्रौ ततः काकान् बहून् रात्रौ दृष्ट्वोलूकेन हिंसितान् दृष्ट्वोलूकेन हिंसितान् द्रौणिः क्रोधसमाविष्टः द्रोणिः क्रोधसमाविष्टः पितुर्वधमनुस्मरन् पितुर्वधमनुस्मरन् पञ्चालानां प्रसुप्तानाम् पञ्चालानां प्रसुप्तानां वधं प्रतिमनो दधे वदं प्रतिमनोदधे वध धमः प्रण वधं प्रतिमनोदधे गत्वा च शिबिरद्वारि गत्वा च शिबिरद्वारि दुर्दृशं दुर्दृशं तत्र राक्षसम् दुर्दृशं तत्र राक्षसम् घोररूपमपश्यत् सः घोररूपमपश्यत् सः दिवमावृत्य धिष्ठितम् दिवमावृत्य धिष्ठितम् तेन व्याघातमस्त्राणाम् तेन व्याघातमस्त्राणाम् क्रियामाणमवेक्ष्य च क्रियमाणमवेक्ष्य च कैसे क्रियमाणमवेक्ष्य च क्रियमाणमवेक्ष्य च द्रौणेर्यत्र विरूपाक्षम् द्रौणिर्यत्र विरूपाक्षम् रुद्रमाराध्य सत्वरः रुद्रमाराध्य सत्वरः यं यत्र यो கொஞ்சம் கூடல please यत्रैव मुक्त्वा राजानाम् अपक्रम्यत्रया त्रयो रथाः सूर्यास्तमनवेलायाम् आसेदुस्ते महद्वनम् न्यग्रोधस्याथ महतः यत्राधस्तादव्य न्यग्रोधस्याथ महतः यत्राधस्ताद्वय यत्राधस्तादव्यवस्थिताः द इस् हलन्त यत्र धस्ताद्व्यवस्थितः यत्राधस्ताद्यवस्थितः सारी ततः आखिरी काको मात्रा इज बहु यत्र धस्ताद्व्यवस्थिताः यत्राधस्ताद्यवस्थिताः ततः काकान् बहून् रात्रौ दृष्ट्वोलूकेन हिंसितान् द्रौणिः क्रोधसमाविष्टः पितुर्वधमनुस्मरन् पाञ्चालानां प्रसुप्तानाम्
प्रसुप्तानां वधं प्रति मनोदधे गत्वा च शिशिवरद्वारि दुर्दृश दुर्दृशं तत्र Again, राक्षसं again, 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 घोररूप again, that line again. गत्- गत्- गत्वा च शिशिरद्वारि Shiviradvari. दुर्दृशं शिरयुर्दृशन्त्र राक्षसं घोररूपमपश्यत् स यत्सः दिवमावृत्य धिष्ठितम् तेन व्याघातमस्त्राणां क्रियमाणमवेक्ष्य च द्रौणिर्यत्र विरूपाक्षं रुद्रमाराध्य सत्वरः Having said these words, the three warriors left Duryodhana and entered into the great forest just when the sun was setting. While they were resting under a large banyan tree, they saw an owl killing innumerable crows at night. Seeing this, Ashwathama, his heart being full of rage, remembering the death of his father, determined to kill the sleeping Panchalas. Going to the gate of the camp, he saw a fearful Rakshasa, his head reaching to the very skies, guarding the door. Seeing also that the Rakshasa obstructed him in his discharge of weapons, he began to worship the three eyed divinity and it pacified him. यत्रैव मुक्त्वा राजानम् अपक्रम्य त्रयो रथाः सूर्यास्तमनवेलायाम् आसेदुस्ते महद्वनम् न्यग्रोधस्याथ महतः यत्राधस्ताव्यवस्थिताः ततः काकान् बहून् रात्रौ दृष्ट्वोलूकेन हिंसितान् द्रौणिः क्रोधसमाविष्टः पितुर्वधमनुस्मरन् पञ्चालानां प्रसुप्तानां वधं प्रतिमनोदधे गत्वा च शिबिरद्वारि दुर्दर्शं तत्र राक्षसं घोररूपमपश्यत् सः दिवमावृत्य तेन व्याघातमस्त्राणां क्रियमाणमवेक्ष्य च द्रौणिर्यत्र विरूपाक्षं रुद्रमाराध्य सत्वरः. Continue. प्रसुप्तानिशि विश्वस्तान् प्रसुप्तानिशि विश्वस्तान् दृष्टद्युम्न पुरोगमान् दृष्टद्युम्न पुरोगमान् पञ्चालान् सपरीवारान् पञ्चालान् सपरीवारान् द्रौपदेयांश्च सर्वशः द्रौपदेयांश्च सर्वशः कृतवर्मणा च सहितः कृतवर्मणा च सहितः कृपेण च निजग्निवान् कृपेण च निजग्निवान् कृपेण च निजघ्निवान् यत्रामुञ्चन्त ते यत्रामुच्यन्त ते पार्थाः यत्रामुच्यन्त ते पार्थाः पञ्चकृष्णबलाश्रयात् पञ्चकृष्णबलाश्रयात् सात्यकिश्च महेश्वासः सात्यकिश्च महेश्वासः शेषाश्च निधनं गताः शेषाश्च निधनं गताः पञ्चालानां प्रसुप्तानाम् पञ्चालानां प्रसुप्तानां यत्र द्रोणसुताद्वधः यत्र द्रोणसुदाद्वतः दृष्टद्युम्नश्च सूतेन धृष्टद्युम्नश्च सूतेन पाण्डवेषु निवेदितः पाण्डवेषु निवेदितः द्रौपदी पुत्रशोकार्ता द्रौपदी पुत्रशोकार्ता पितृभ्रातृवधार्दिता पितृभ्रातृवदा
धार्तिदाः No visarga. सारी द्रौपदी पुत्र शोकार्ता पितृभातृ पितृभ्रातृवधार्दिता कृतानशन संकल्पा कृतानशन संकल्पा यत्र यत्र भर्तृनुपाविशत् यत्र बध्रुनुपाविशत् भर्तॄन् उपाविशत् यत्र भर्तॄनुपाविशत् यत्र भर्तृनुपाविशत् द्रौपदी वचनाद्यत्र द्रौपदी वचनाद्यत्र भीमो भीमपराक्रमः भीमो भीमपराक्रमः यन्तस्याश्चिकीर्षन् वै प्रियन्तस्याश् प्रियन्तस्याश्चिकिश sorry repeat ma please यन्तस्याश्चिकीर्षन् वै तस्याश्चिक प्रियन्तस्याश्चिकीर्षन् वै गदामादाय वीर्यवान् गदा मादाय वीर्यवान् अन्वधावत्सु संक्रुद्धः अन्वधावत्सु संक्रुद्धः sorry अन्वधावत्सु संक्रुद्धः संक्रुद्धः अन्वधावत्सु संक्रुद्धः My dear, Sankruddha. Ka is there, no? I will not say You are अन्वध saying it is Sankruddha. ing Sankruddha. Ganga's संक्रुद्ध na. gang only I am saying Ganga's ing But you are saying Sankruddha. okay अन्वधावत्सु संक्रुद्धः भारद्वाजङ्गुरोः सुतम् भारद्वाजङ्गुरोः सुतम् भीमसेन भयाद्यत्र भीमसेन भयाद्यत्र दैवेनाभिप्रचोदितः दैवेनाभिप्रचोदितः वित्वा दैवेनाभिप्रचोदितः अपाण्डवायेति रुषा अपाण्डवायेति रुषा द्रौणीरस्त्रमवासृजत् द्रोणेरस्त्रमवासृजत् You can do it till प्रसुप् here. प्रसुप्तानिशि प्रसुप्तानिशि विश्वस्तान् दृष्टद्युम्नुप पुरोगमान् पञ्चालान् सपरिवारान् द्रौपदे याश्च सर्वशः कृतर्थः पार्थाः पञ्चकृष्णबलास् स्वयात् सात्यकिश्च महेश्वरधनं गदाः पञ्चालानां प्रसुप्तानधः धृष्टद्युम्नश्च सूतेन पाण्डवेषु धृष्टद्युम्नश्च सूतेन पाण्डवेषु निवेदितः द्रौपदी पुत्रशोकार्ता पितृभ्रातृपदादिता कृता कृता नशनसङ्कल्पा यत्र भद्रुणुपाविशत् द्रौपदी वचनाद्यत्र भीमो भीमपराक्रमः प्रियन्तस्याश्चिकीर्षन् वै गदामादाय वीर्यवान् अन्वधावत्सु संक्रुद्धः
भारद्वाजं गुरोः भीमसेन भयाद्यत्र दैवनाभिप्रचोदितः अपाण्डवायेति रुषा द्रौणिरस्त्रमवासृजत्। Okay. Thank you, Lalita Ma. My internet is Sorry. giving me some, no, my internet is, I think, having some issue. Okay. So then accompanied by Kripa and Kritavarma, he entered the camp and killed all the sons of Draupadi and all the family of Panchalas, including Dhrishtadyumna, when they were all unsuspectingly sleeping on their beds. Only Satyaki and the five Pandavas escaped through the counsel of Krishna. The charioteer of Dhrishtadyumna brought to the Pandavas the news of the massacre of the slumbering Panchalas by the son of Drona. Draupadi grieved by the death of her father, brother, and sons, sat before her husbands, and resolved to die of fasting. Then Bhima of fearful deed, being moved by words of Draupadi, determined to please her, he speedily took up his club and ran in pursuit of the son of his preceptor. The son of Drona, out of fear of Bhima, and as fate would have, it discharged the celestial weapon, crying, "Let it make the world free of all the Pandavas." प्रसुप्तानिशि विश्वस्तान् धृष्टद्युम्न पुरोगमान् पञ्चालान् सपरीवारान् द्रौपदेयांश सर्वशः कृतवर्मणा च सहितः कृपेण च निजघ्निवान् यत्र मुच्यन्त ते पार्थाः पञ्चकृष्णबलाश्रयात् सात्यकिश्च महेश्वासः शेषाश्च निधनं गताः पञ्चालानां प्रसुप्तानां यत्र द्रोणसुताद्वधः दृष्टद्युम्नश्च सूतेन पाण्डवेषु निवेदितः द्रौपदी पुत्रशोकार्ता पितृभ्रातृवधार्दिता कृतानशनसङ्कल्पा यत्र भर्तृनुपाविशत् द्रौपदी वचनाद्यत्र भीमो भीमपराक्रमः प्रियन्तस्याश्च कीर्षन् वै गदामादाय वीर्यवान् अन्वधावत्सु सङ्क्रुद्धः भारद्वाजं गुरोः सुतं भीमसेने भीमसेन भयाद्यत्र दैवेनाभिप्रचोदितः अपाण्डवायेति रुषा द्रौणिरस्त्रमवासृजत्. Lakshmiji, do today also you have to leave to get the kids, drop the kids to class, or today you're there? No, no, I'm there today. I'm Okay. there. Okay, fine. Then I'll take it in order. Sachinji, मैवमित्यब्रवीत् कृष्णः मैवमित्यब्रवीत् कृष्णः इत्यब्रवीत् द्वित्वा मैवमित्यब्रवीत् कृष्णः समयंस्तस्य तद्वचः शमयंस्तस्य तद्वचः यत्रास्त्रमस्त्रेण च तत् यत्रास्त्रमस्त्रेण च तत् शमयामास फाल्गुनः. So ch will become sh when we open the sandhi. Tach will become tat. So ending with tat, the first pada, and then starting with shamayamasa falgunah. शमयामास फाल्गुनः द्रोणेश्च द्रोह बुद्धित्वम् द्रोणेश्च द्रोहबुद्धित्वम् कृत्वा द्रोणेश्च द्रोणेश्च द्रोहबुद्धित्वम् वीक्ष्य पापात्मनस्तदा वीक्ष्य पापात्मनस्तदा द्रौणिद्वैपायनादीनाम् द्रौणिद्वैपायनादीनाम् शापाश्चान्योन्यकारिताः शापाश्चान्योन्यकारिताः मणिम् तथा समादाय मणिम् तथा समादाय
द्रोणपुत्रान् महारथान् द्रोणपुत्रान् महारथात् पाण्डवा प्रददुहृष्टाः पाण्डवाः पाण्डवाः प्रददुहृष्टाः पाण्डवाः प्रददुर्हष्टाः Pra is not there. Pradadu पाण्डवाः प्रददुर्दष्टाः Dadu hृष्टाः. ददुर्हृष्टाः पाण्डवाः प्रददुर्हष्टाः We are saying dadur. So ra is not there. Pradadu hृष्टाः. पाण्डवाः प्रददुर्हृष्टाः द्रौपद्यै जितकाशिनः द्रौपद्ये जितकाशिनः एतद्वै दशमं पर्व एतद्वै दशमं पर्व सौप्तिकं समुदाहृतम् सौप्तिकं समुदाहृतम् अष्टादशास्मिन् अध्यायाः अष्टादशास्मिन्नध्यायाः पर्वण्युक्ता महात्मना पर्वण्युक्ता महात्मना श्लोकानां कथितान्यत्र श्लोकानां कथितान्यत्र शतान्यष्टौ प्रसङ्ख्यया शतान्यष्टौ प्रसङ्ख्यया श्लोकाश्च सप्ततिः प्रोक्ता श्लोकाश्च सप्ततिः प्रोक्ता मुनिना ब्रह्मवादिना मुनिना ब्रह्मवादिना मैवमित्यब्रवीत् कृष्णः शमयंस्तस्य तद्वचः यत्रास्त्रमस्त्रेण च तत् शमयामास फाल्गुनः द्रोणेश्च द्रोणेश्च द्रोहबुद्धित्वं वीक्ष्य पापात्मनस्तदा द्रौणिद्वैपायनादीनां शापाश्चान्योन्यकारिताः मणिं तथा समादाय द्रोणपुत्रान् महारथात् पाण्डवाः प्रददुहृष्टाः द्रौपद्यै जितकाशिनः एतद्वै दशमं पर्व सौप्तिकं समुदाहृतम् अष्टादशास्मिन्नध्यायाः पर्वण्युक्ता महात्मना मुनिना ब्रह्मवादिना My connection is terrible today. It was never so bad, but today it is. Krishna neutralized the words by saying, "This shall not be," and Arjuna neutralized the weapon by one of his own. Seeing the wicked, it means that he had sent no one astra. So let the world be free of Pandavas. For that, Krishna neutralized by the words by saying, "This shall not be." So it's a continuation. And then Arjuna also neutralized that weapon by one of his own. Okay. Seeing the wicked intention of Ashwatthama, Dvaipayana cursed him, and he too cursed Dvaipayana. The Pandavas took the jewel on the head of Ashwatthama, and they, with much pleasure, presented it to the aggrieved and sorrowing Draupadi. These matters are dwelt with in this 10th Sauptika Parva. The great Vyasa composed it in 18 chapters, underline 18 chapters. The number of shlokas composed in it by the great reciter of the sacred truths is 870, underline 870. So that's why, when we began this terrible 10th Parva, we started with the meaning of 289 verse. We describe the contents of terrible. So it's terrible, something which is adharmic about Ashwatthama. It's seeing the owl doing killing the crows in the night. So he got an idea that he can also kill sons of Draupadi in the night, Panchalas in the night. So completely adharmic. There is no logic. What all we get to see is there only in the world. What is not there in Mahabharata is not there in the world.
So how many ever 1,000 years ago, the story of the world is this. What we see now is also this only. मैवमित्यब्रवीत् कृष्णः शमयंस्तस्य तद्वचः यत्रास्त्रमस्त्रेण च तत् शमयामास फाल्गुनः द्रोणेश्चद्रोह बुद्धित्वम् वीक्ष पापात्मनस्तदा द्रौणिद्वैपायनादीनाम् शापश्चान्योन्यकारिताः मणिम् तथा समादाय द्रोणपुत्रान् महारथात् पाण्डवाः प्रददुः हृष्टाः द्रौपद्यै जितकाशिनः एतद्वै दशमं पर्व सौप्तिकं समुदाहृतम् अष्टादशास्मिन् अध्यायाः पर्वण्युक्ता महात्मना श्लोकानां कथितान्यत्र शतान्यष्टौ प्रसङ्ख्यया श्लोकाश्च सप्ततिः प्रोक्ता मुनिना ब्रह्मवादिना सौप्तिकेशिके सम्बन्धे सौप्तिकैशिके सम्बद्धे सौप्तिकैशिके सम्बद्धे पर्वण्युत्तमतेजसी पर्वण्युत्तमतेजसी अत ऊर्ध्वमिदं प्राहुः अत ऊर्ध्वमिदं प्राहुः स्त्रीपर्वकरुणोदयम् स्त्रीपर्वकरुणोदयम् पुत्रशोकाभिसन्तप्तः पुत्रशोकाभिसन्तप्तः प्रज्ञाचक्षुर्नराधिपः प्रज्ञाचक्षुर्नराधिपः कृष्णोपनीता यत्रासौ कृष्णोपनीतां यत्रासौ आयसीं प्रतिमां दृढा आयसीं प्रतिमां दृढाम् भीमसेनद्रोहबुद्धिः भीमसेनद्रोहबुद्धिः सेनद्रोह धृतराष्ट्रो बभञ्जः धृतराष्ट्रो बभञ्जः तथा शोकाभितप्तस्य तथा शोकाभितप्तस्य धृतराष्ट्रस्य धीमतः धृतराष्ट्रस्य धीमतः संसारगहनं बुद्ध्या संसारगहनं बुद्ध्या हेतुभिर्मोक्षदर्शनैः हेतुभिर्मोक्षदर्शनैः विदुरेण च यत्रास्य विदुरेण च यत्रास्य राज्ञाश्वासनं कृतम् राज्ञ आश्वासनकृतम् आश्वासनं कृतम् राज्ञ आश्वासनं कृतम् धृतराष्ट्रस्य चात्रैव धृतराष्ट्रस्य चात्रैव कौरवायोधनं तथा कौरवायोधनं तथा सान्तःपुरस्य गमनम् सान्तःपुरस्य गमनम् शोकार्तस्य प्रकीर्तितम् शोकार्तस्य प्रकीर्तितम् कृत्वा शोकार्तस्य प्रकीर्तितम् शोकार्तस्य प्रकीर्तितम् विलापो वीरपत्नीनाम् विलापो वीरपत्नीनाम् यत्रातिकरुणस्मृतः यत्रातिकरुणस्मृतः क्रोधावेशः प्रमोहश्च क्रोधावेशप्रमोहश्च गान्धारी धृतराष्ट्रयोः गान्धारी धृतराष्ट्रयोः यत्र तान् क्षत्रियाः शूरान् यत्र तान् क्षत्रियाशूरान् क्षत्रियाः शूरान् यत्र तान् क्षत्रियाशूरान् सङ्ग्रामेष्वनिवर्तिनः सङ्ग्रामेष्वनिवर्तिनः पुत्रान् भ्रातॄन् पितॄंश्चैव पुत्रान् भ्रातॄन् पितॄंश्चैव ददृशुर्निहतान् रणे ददृशुर्निहतान् रणे
सौप्तिकैशीकेशं सम्बद्धे सौप्तिकैशीकेशम्बद्धे पर्वण्युत्तमतेजसी अत ऊर्ध्वमिदं प्राहुः स्त्रीपर्वकरुणोदयम् पुत्रशोकाभिसन्तप्तः प्रज्ञाचक्षुर्नराधिपः कृष्णोपनीतां यत्रासौ अवायसीं प्रतिमां दृढाम् Ahahaha. Yatrasau. Then ava is not there. Ayasi. It is yantavanta sandhi. So au and a has become av. So when you will open the sandhi, the va will go. Va is not there. कृष्णोपनीतां यत्रासौ Krishnopaneetam nidirgha. Then only the tune will fit. कृष्णोपनीतां यत्रासौ आयसीं प्रतिमां दृढाम् भीमसेन भीमसेन द्रोहबुद्धिः Droha. Unless that vitva is done, the tune will not fit. भीमसेन द्रोहबुद्धिः धृतराष्ट्रो बभञ्जः तथा Bhanja, babhanja. धृतराष्ट्रो बभञ्जः तथा शोकाभितप्तस्य धृतराष्ट्रस्य धीमतः संसारगहनं बुद्ध्या हेतुभिर्मोक्षदर्शनैः विदुरेण च यत्रास्य राज्ञम् आश्वासनं कृतम् धृतराष्ट्रस्य चात्रैव कौरवायोधनं तथा सान्तःपुरस्य गमनं शोकार्तस्य प्रकीर्तितम् विलापो वीरपत्नीनां यत्रातिकरुणस्मृतः क्रोधावेशः प्रमोहश्च गान्धारी धृतराष्ट्रयोः यत्र तान् क्षत्रियाः शूरान् सङ्ग्रामेष्वनिवर्तिनः पुत्रान् भ्रातॄन् पितॄंश्चैव ददृशुर्निहतान् रणे. So the great Rishi has put together two parvas, namely Sauptika and Aikshika in this parva. Then the most pathetic parva called Stri is told. So underline the word Stri. Then greatly wise Dhritarashtra, being much afflicted by the death of his sons, moved with vengeance, crushed into pieces an iron statue. So that Ayasi is the iron statue. Ayasim Pratima Dridha. The substitute for Bhima, placed before him by Krishna. Then Vidura consoled the great king by removing his worldly affections with reasons pointing to the final emancipation. This is described the journey. Then is described the journey of Dhritarashtra with the ladies of his house to the field of battle. Then were the pathetic and heart-rending lamentations of the wives of the heroes, the wrath of Gandhari and Dhritarashtra, and their falling into a swoon. Then did the ladies see those heroes, their slain sons, brothers, and father lying on the battlefield. सौप्तिकैषीके सम्बद्धे पर्वण्युत्तमतेजसी अत ऊर्ध्वमिदं प्राहुः स्त्रीपर्वकरुणोदयम् पुत्रशोकाभिसन्तप्तः प्रज्ञाचक्षुर्नराधिपः कृष्णोपनीतां यत्रासौ आयसीं प्रतिमां दृढाम् भीमसेनद्रोहबुद्धिः धृतराष्ट्रो बभञ्जः तथा शोकाभितप्तस्य धृतराष्ट्रस्य धीमतः संसारगहनं बुद्ध्या हेतुभिर्मोक्षदर्शनैः विदुरेण च यत्रास्य राज्ञाश्वासनं कृतं धृतराष्ट्रस्य चात्रैव कौरवायोधनं तथा सान्तःपुरस्य गमनं शोकार्तस्य प्रकीर्तितम् विलापो वीरपत्नीनां यत्रातिकरुणस्मृतः क्रोधावेशः प्रमोहश्च
गान्धारी धृतराष्ट्रयोः यत्र तान् क्षत्रियाः शूरान् सङ्ग्रामेष्वनिवर्तिनः पुत्रान् भ्रातॄन् पितॄंश्चैव ददृशुर्निहतान् रणे पुत्रपौत्रवधार्तायः पुत्रपौत्रवदार्तायः धार्ताध्वमः प्राण पुत्रपौत्रवधार्तायः तथात्रैव प्रकीर्तिता तथा त्रैव प्रकीर्तिता त्रैव प्रकीर्ति द्वित्वा तथा त्रैव प्रकीर्तिता गान्धार्याश्चापि कृष्णेन गान्धार्याश्चापि कृष्णेन क्रोधोपशमनक्रिया क्रोधोपशमनक्रिया यत्र राजा महाप्राज्ञः यत्र राजा महाप्राज्ञः सर्वधर्मभृतां वरः सर्वधर्मभृतां वरः राज्ञान्तानि शरीराणि राज्ञां तानि शरीराणि दाहयामास शास्त्रतः दाहयामास शास्त्रतः तोयकर्माणि चारब्धे तोयकर्माणि चारब्धे राज्ञामुदकदानिके राज्ञामुदकदानिके गूढोत्पन्नस्य चाख्यानम् गूढोपन्नस्य चाख्यानम् गूढोत्पन्न गूढ- गूढो गूढोत्पन्नस्य आहा गूनो गू गूढो गूढोत्पन्नस्य चाख्यानम् कर्णस्य पृथयात्मनः कर्णस्य पृथयात्मनः सुतस्यैतदिह प्रोक्तम् सुतस्यैतदिह प्रोक्तम् व्यासेन परमर्षिणा व्यासेन परमर्षिणा एतदेकादशं पर्वम् एतदेकादशं पर्वम् शोकवैक्लव्यकारणम् शोकवैक्लव्यकारणम् प्रणीतं सज्जनमनः प्रणीतं सज्जनमनः वैक्लव्याश्रुप्रवर्तकम् श्रुपवर्तकम् प्रणीतं सज्जनमनः वैक्लव्याश्रुप्रवर्तकम् प्रणीतं सज्जनमनः वैक्लव्याश्रुप्रवर्तकम् सप्तविंशतिरध्यायाः सप्तविंशतिरध्यायाः पर्वण्यस्मिन् प्रकीर्तिताः पर्वण्यस्मृ प्रकीर्तिताः श्लोकसप्तशती चापि श्लोकसप्तशती चापि पञ्चसप्ततिसंयुता पञ्चसप्ततिसंयुता सङ्ख्यया भारताख्यानम् सङ्ख्यया भारताख्यानम् उक्तं व्यासेन धीमता उक्तं व्यासेन धीमता पुत्रपौत्रवधार्तायः तथा त्रैव प्रकीर्तिता गान्धार्याश्चापि कृष्णेन क्रोधोपशमनक्रिया यत्र राजा महाप्राज्ञः सर्वधर्मभृतां वरः राज्ञां तानि शरीराणि दाहयामास शास्त्रतः तोयकर्माणि चारब्धे राज्ञामुदकदानिके गूढोत्पन्नस्य चाख्यानम् कर्णस्य पृथयात्मनः सुतस्यैतदिह प्रोक्तम् व्यासेन परमर्षिणा एतदेकादशं पर्व शोकवैक्लव्यकारणम् प्रणीतं सज्जनमनः वैक्लव्याश्रुप्रवर्तकम्
सप् पर्वण्यस्मि प्रकीर्तिताः श्लोकसप्तशती चापि पञ्चसप्तति संयुता सङ्ख्यया भारताख्यानम् उक्तं व्यासेन धीमता। The pacification by Krishna of the wrath of Gandhari, who was greatly afflicted by the death of her sons and grandsons. The cremation of the chiefs and potentates by the king Yudhishthira, the greatly wise and the foremost of all virtuous men, according to due rites. When the presentation of water to the deceased princess was commenced, Kunti acknowledged Karna, her son born in secret. All this has been described by the great Rishi Vyasa in the most pathetic 11th Parva. Its perusal moves very hard and draws tears from every eye. It contains 27 chapters, underline 27, and its number of slokas is 775, underline that. So 11th Parva. 11th Parva name is Stri Parva. पुत्रपौत्रवधार्तायः तथात्रैव प्रकीर्तिता गान्धार्याश्चापि कृष्णेन क्रोधोपशमनक्रिया यत्र राजा महाप्राज्ञः सर्वधर्मभृतां वरः राज्ञान्तानि शरीराणि दाहयामास शास्त्रतः तोयकर्माणि चारब्धे राज्ञामुदकदानिके गूढोत्पन्नस्य चाख्यानम् कर्णस्य पृथयात्मनः सुतस्यैतदिह प्रोक्तम् व्यासेन परमर्षिणा एतदेकादशं पर्व शोकवैक्लव्यकारणम् प्रणीतं सज्जनमनः वैक्लव्याश्रुप्रवर्तकम् 27 पर्वण्यस्मि प्रकीर्तिताः श्लोकसप्तशती चापि 570 संयुता सङ्ख्यया भारताख्यानम् उक्तं व्यासेन धीमता। लक्ष्मीजी नंबर 323 अतः परं शांति पर्व अतः परं शान्ति पर्व द्वादशं बुद्धिवर्धकम् द्वादशं बुद्धिवर्धनम् वर्धनम् okay I said वर्धकम् I think द्वादशं बुद्धिवर्धनम् द्वादशं बुद्धिवर्धनम् यत्र निर्वेदमापन्नः यत्र निर्वेदमापन्नः धर्मराजो युधिष्ठिरः धर्मराजो युधिष्ठिरः घातयित्वा पितृभ्रातॄन् घातयित्वा पितॄन् भ्रातॄन् पुत्रान् सम्बन्धि मातुलान् पुत्रान् सम्बन्धि मातुलान् शान्तिपर्वणि धर्माश्च शान्तिपर्वणि धर्माश्च व्याख्याताः शारतल्पिकाः व्याख्याताः शारतल्पिकाः राजभिर्वेदितव्यास्ते राजभिर्वेदितव्यास्ते सम्यग् ज्ञानबुभुत्सुभिः सम्यक् ज्ञानबुभुत्सुभिः आपद्धर्माश्च तत्रैव आपद्धर्माश्च तत्रैव कालहेतुप्रदर्शिनः कालहेतुप्रदर्शिनः बुद्ध्वा पुरुषः सम्यक् यान् बुद्ध्वा पुरुषः सम्यक् सर्वज्ञत्वमवाप्नुयात् सर्वज्ञत्वम् अवाप्नुयात् मोक्षधर्माश्च कथिताः विसर्ग मोक्ष मोक्षधर्माश्च कथिताः
विचित्रा बहुविस्तराः विचित्रा बहुविस्तराः द्वादशं पर्व निर्दिष्टम् द्वादशं पर्व निर्दिष्टम् एतत् प्राज्ञजनप्रियम् एतत् प्राज्ञजनप्रियम् अत अत्र पर्वणि विज्ञेयम् अत्र पर्वणि विज्ञेयम् अध्यायानां अध्यायानांशतत्रयम् त्रिंशच्चैव तथाध्यायाः त्रिंशच्चैव तथाध्यायाः नव चैव तपोधनाः नव चैव तपोधनाः चतुर्दशसहस्राणि चतुर्दशसहस्राणि चतुर्ण हा, चतुर्दश चतुर्दशसहस्राणि तथा सप्तशतानि च तथा सप्तशतानि च सप्तश्लोकास्तथैवात्र सप्तश्लोकास्तथैवात्र पञ्चविंशतिसङ्ख्यया पञ्चविंशतिसङ्ख्यया अत ऊर्ध्वं च विज्ञेयम् अथ अत ऊर्ध्वं अत ऊर्ध्वं च विज्ञेयम् अनुशासनमुत्तमम् अनुशासनमुत्तमम् अतः अतः परं शान्तिपर्व द्वादशं बुद्धिवर्धनम् यत्र निर्वेदमापन्नः धर्मराजो युधिष्ठिरः घातयित्वा पितॄन् भ्रातॄन् पुत्रान् सम्बन्धि मातुलान् शान्तिपर्वणि धर्माश्च व्याख्याताः शारतल्पिकाः राजभिर्वेदितव्यास्ते सम्यक् ज्ञानबुभुत्सुभिः आपद्धर्माश्च तत्रैव कालहेतुप्रदर्शिनः यान् बुद्ध्वा पुरुषः सम्यक् सर्वज्ञत्वम् अवाप्नुयात् मोक्षधर्माश्च कथिताः विचित्रा बहुविस्तराः द्वादशं पर्व निर्दिष्टम् एतत् प्राज्ञजनप्रियम् अत्र पर्वणि विज्ञेयम् अध्यायानांशतत्रयम् त्रिंशच्चैव तथाध्यायाः नव चैव तपोधनाः चतुर्दशसहस्राणि तथा सप्तशतानि च सप्तश्लोकास्तथैवात्र पञ्चविंशतिसङ्ख्यया अत ऊर्ध्वम् अत ऊर्ध्वं च विज्ञेयम् अनुशासनमुत्तमम् Then comes the Shanti Parva, underline Shanti Parva, the 12th in number. That means the 12th Parva is the Shanti Parva. Keep it in mind, which increases the understanding. It relays the despondency of Yudhishthira. So increases the understanding. They have translated from Buddhi Vardhana. So Buddhi is not understanding, but the translation is given like that. So we will have to correlate and then add our own understanding into it. That this Dvadasha, see in the shloka, Ataf Param Shanti Parvam Dvadasham Buddhi Vardhanam. And in the translation, we feel that which increases the understanding. So Buddhi Vardhana and understanding the increasing the understanding, the shade is little different. So we'll have to take as Buddhi Vardhana only as Shanti Parva. It relates the despondency of Yudhishthira on his having slain his fathers, brothers, sons, maternal uncles, and relations by marriage. There is related how Bhishma taught laws and duties worth the study of kings who desire to possess knowledge. If a person understands them, he attains to consummate knowledge. The mysteries of all final emancipation is also elaborately discussed. This 12th Parva, the favorite of the wise, contains 339 chapters.
Where is 39 written on that shloka? No, it is coming in the next shloka. Trimshatchaiva tathadhyayah, Nava chaiva tapodhana. So the meaning is given as the previous, but the lines are divided. Over in 327, Vidneyam Adhyanam Shatatrayam. Shatatrayam is 300. Then this 39 chapters were 339. That is in the next 328. Trimshat Chaiva Tathadhyayah Nava Chaiva Tapodhya. Okay. So yeah, sometimes the meaning we will have to correlate where the words are. It may not match each time. Hmm? So I've just said one of that example. Orushis, the son of Parashara, has described this Parva in 14,732 shlokas. So underline this also. The first 339 chapters and then 14,732 shlokas. And now next comes the Anushasana Parva. Underline Anushasana word. That is 13th Parva. अतः परं शान्तिपर्व द्वादशं बुद्धिवर्धनं यत्र निर्वेदमापन्नः धर्मराजो युधिष्ठिरः घातयित्वा पितॄन् भ्रातॄन् पुत्रान् सम्बन्धि मातुलान् शान्तिपर्वाणि धर्माश्च व्याख्याता शारतल्पिकाः राजभिर्वेदितव्यास्ते सम्यग् ज्ञानबुभुत्सुभिः आपद्धर्माश्च तत्रैव कालहेतुप्रदर्शिनः यान् बुद्ध्वा पुरुषः सम्यक् सर्वज्ञत्वमवाप्नुयात् मोक्षधर्माश्च कथिताः विचित्रा बहुविस्तराः द्वादशं पर्व निर्दिष्टम् एतत् प्राज्ञजनप्रियम् यत्र पर्वणि विज्ञेयम् अध्यायानां शतत्रयम् विंशच्चैव तथाध्यायाः नव चैव तपोधनाः चतुर्दशसहस्राणि तथा सप्तशतानि च सप्तश्लोकास्तथैवात्र पञ्चविंशतिसङ्ख्यया अत ऊर्ध्वं च विज्ञेयम् अनुशासनमुत्तमम् कंटिन्यू यत्र यत्र प्रकृतिमापन्नः यत्र प्रकृतिमापन्नः श्रुत्वा धर्मविनिश्चयम् श्रुत्वा धर्मविनिश्चयम् भीष्माद्भागीरथी पुत्रात् भीष्माद्भागीरथी पुत्रात् गुरुराजो युधिष्ठिरः गुरुराजो युधिष्ठिरः व्यवहारोऽत्र कार्त्स्न्येन व्यवहारोऽत्र कात्स्न्येन धर्मार्थी यः प्रकीर्तितः धर्मार्थी यः प्रकीर्तितः विविधानां च दानानां विविधानां च दानानां फलयोगाः प्रकीर्तिताः फलयोगाः प्रकीर्तिताः पात्रविशेषाश्च तथा पात्रविशेषाश्च दानानां च परो विधिः दानानां च परो विधिः आचारविधियोगश्च आचारविधियोगश्च सत्यस्य च परागतिः सत्यस्य च परागतिः महाभाग्यं गवां चैव महाभाग्यं गवां चैव ब्राह्मणानां तथैव च ब्राह्मणानां तथैव च रहस्यं चैव धर्माणाम् रहस्यं चैव धर्माणाम् देशकालोपसंहितम् देशकालोपसंहितम् एतत्सु बहुवृत्तान्तम् एतत्सु बहुवृत्तान्तम् उत्तमं चानुशासनम् उत्तमं चानुशासनम् भीष्मस्यात्रैव सम्प्राप्तिः
भीष्मस्यात्रैव सम्प्राप्तिः स्वर्गस्य परिकीर्तिताः स्वर्गस्य परिकीर्तिताः एतत्त्रयोदशं पर्व एतत्त्रयोदशं पर्व धर्मनिश्चयकारकम् धर्मनिश्चयकारकम् ध्यायानां शतं त्वत्र अध्यायानां शतं त्वत्र चत्वारिंशदेव तु चत्वारिंशदेव तु लोकानां तु सहस्राणि श्लोकानां तु सहस्राणि प्रोक्तान्यष्टौ प्रसङ्ख्यया प्रोक्तान्यष्टौ प्रसङ्ख्यया ततोऽश्वमेधिकं नाम सोरि ततोऽश् ततोऽश्वे ततोऽश्वमेधिकं नामः इस् इट् नाम ओके ततोऽश्वमेधिकं नाम पर्व पर्व प्रोक्तं चतुर्दशम् पर्व प्रोक्तं चतुर्दशम् यत्र प्रकृतिमापन्नः श्रुत्वा धर्मविनिश्चयम् भीष्माद्भागीरथी पुत्रात् पुरुराजो युधिष्ठिरः व्यवहारोऽत्र कात्स्न्येन धर्मार्थी यः प्रकीर्तितः विविधानां च दानानां फलयोगाः प्रकीर्तिताः तथा पात्रविशेषाश्च दानानां च परो विधिः आचारविधियोगश्च सत्यस्य च परागतिः महाभाग्यं गवां चैव ब्राह्मणानां तथैव च रहस्यं चैव धर्माणां देशकालोपसंहितम् एतत्सु बहुवृत्तान्तम् उत्तमं चानुशासनम् भीष्मस्यात्रैव सम्प्राप्तिः स्वर्गस्य परिकीर्तिताः एतत्त्रयोदशं पर्व It's not there. धर्मनिश्चय sorry Parikirtita. Visarga is not there. not there okay भीष्मस्यात्रैव सम्प्राप्तिः स्वर्गस्य परिकीर्तिता एतत्त्रयोदशं पर्व धर्मनिश्चयकारकम् अध्यायानां शतं त्वत्र षट्चत्वारिंशदेव तु श्लोकानां तु सहस्राणि प्रोक्तान्यष्टौ प्रसङ्ख्यया ततोऽश्वमेधिकं नाम पर्व प्रोक्तं चतुर्दशम् Hmm. So now this Anushasan Parva's description starts. The king of the Kurus, Yudhishthira, was consoled by hearing the expositions of duties by the son of Bhagirathi Bhishma. It then treats the rules, dharma and artha in detail, then the various rules of charity and its different merits. The different merits of charity according to the subjects of charity, the rules of living, the ceremonials of individual duty, and the matchless merits of truth. It describes the great merit of Brahmanas and kind, and it reveals the duties in relation to time and place. All these excellent matters have been treated in this Anushasana Parva, containing varieties of incidents. It also describes ascension of Bhishma to heaven. This is the 13th Parva, which describes the certainty of righteousness. It contains 146 chapter. Underline that 146 chapter, and that I hope you have underlined the Anushasana Parva name also. And the number of shlokas in it are 8,000. Then comes the 14th. So 8,000 you have to underline. Then comes the 14th Parva, Ashwamedhika. Underline that word and keep. यत्र प्रकृतिमापन्नः श्रुत्वा धर्मविनिश्चयम्
भीष्माद् भागीरथी पुत्रात् कुरुराजो युधिष्ठिरः व्यवहारोऽत्र कार्त्स्येन ब्रह्मार्थी यः प्रकीर्तितः विविधानां च दानानां फलयोगाः प्रकीर्तिताः तथा पात्रविशेषाश्च दानानां च परो विधिः आचारविधियोगश्च सत्यस्य च परागतिः महाभाग्यं गवां चैव ब्राह्मणानां तथैव च रहस्यं चैव धर्माणां देशकालोपसंहितम् एतत्सु बहुवृत्तान्तम् उत्तमं चानुशासनम् भीष्मस्यात्रैव सम्प्राप्तिः स्वर्गस्य परिकीर्तिता एतत्त्रयोदशं पर्व धर्मनिश्चयकारकम् अध्यायानां शतं त्वत्र षट्चत्वारिंशदेव तु श्लोकानां तु सहस्राणि प्रोक्तान्यष्टौ प्रसङ्ख्यया ततोऽश्वमेधिकं नाम पर्व प्रोक्तं चतुर्दशम् कंटिन्यू तत्संवर्तम sorry तत्संवर्तमरुत्तीयम् तत्संवर्तमरुत्तीयम् यत्राख्यानमनुत्तमम् यत्राख्यानमनुत्तमम् सुवर्णकोश सम्प्राप्तिः सुवर्णकोशसम्प्राप्तिः जन्म चोक्तं परीक्षितः जन्मचोक्तं परीक्षितः. This Anushasanika Parva which we finished reading, do you remember what we are doing in Anushasanika Parva? What reading we are doing? Bhagavatam. No, Vishnu Sahasranama. Vishnu Bhagavatam is a Purana, not a part of Mahabharata. Puranas are Ashtadasha Puranas, that's separate. So Bhagavad and there's a Mahabharata and Ramayana are part of our history. It is Itihasa. We are taught only this lineage of Babur and this and Aurangzeb in our history. Our history is this. Ramayana and Mahabharata is our history. Who were the kings? What were the states? What is taught? What dharma is? Our religion doesn't sit and teach of converting and capturing lands and all. It is called adharma. For capturing lands, the Yuddha has happened, the Mahabharata has happened. So, this is history, Mahabharata. So, this Purana, there are 18 Puranas. So, those who are finding difficult with the Upanishads, Vedas and all, the crude Vedanta, you have to go very technical. I don't know whether you all have attended any technical sessions of Vedanta. They are really, they really grill the mind and it's very dry, okay? But when the same Vedanta, if it is coming in the story format, it becomes interesting. So Puranas are describing Vedanta in the story format. Like a good teacher in our school who would animate things, the subject would be favorite for us. But the teacher who would not animate and just teach the raw subject as it is seriously would feel boring if you're not interested. And that subject you would not like. So to bring life in the serious matters is this Purana. The serious matters are Vedanta. So you're still learning Vedanta in Puranas, but there is a lot of stories behind it, which makes it interesting. So Purana is not a part of Mahabharata is part of history. Purana is part of Vedanta. Okay, so in the end, we say Vishnu Puran. How do we? Shatasahasrite, Mahabharate, Shatasahasrikayam Samhita, Anuशासनिक Parvani, Bhishma Yudhishthira Samvade. So it is all over in that Anuशासनिक Parva, which we just read now. So in that, the Vishnu Sahasranam comes. Okay. So now let's get up. So that is the 13th Parva. Now we are doing 14th Parva, Ashwamedhika Parva. And where did we land up in? Okay.
Suvarnakosha Sampradaya Janma Choktam Parikshita. Parikshita's Janma is happening now in this 14th one. Continue. Dagdhasyastragmina purvam दग्धस्यास्त्राग्निना पूर्वम् Krishnat Sanjeevanam Punaha कृष्णात् सञ्जीवनं पुनः Charyayam Hayamutsrishtam चर्यायां हयमुत्सृष्टम् पाण्डवस्यानुगच्छतः पाण्डवस्यानुगच्छतः तत्र तत्र च युद्धानि तत्र तत्र च युद्धानि राजपुत्रैरमर्षणैः राजपुत्रैरमर्षणैः चित्राङ्गदायाः पुत्रेण चित्राङ्गदायाः पुत्रेण पुत्रिकाया धनञ्जयः पुत्रिकाया धनञ्जयः सङ्ग्रामे बभ्रुवाहेन सङ्ग्रामे बभ्रुवाहेन संशयं चात्र दर्शितः संशयं चात्र दर्शितः अश्वमेधे महायज्ञे अश्वमेधे महायज्ञे नकुलाख्यानमेव च नकुलाख्यानमेव च इत्याश्वमेधिकं पर्व इत्याश्वमेधिकं पर्व प्रोक्तमेतन्महाद्भुतम् प्रोक्तमेतन्महाद्भुतम् अध्यायानां शतं चैव अध्यायानां शतं चैव त्रयोऽध्यायाश्च कीर्तिताः त्रयोऽध्यायाश्च कीर्तिताः त्रीणि श्लोकसहस्राणि त्रीणि श्लोकसहस्राणि तावन्त्येव शतानि च तावन्त्येव शतानि च विंशतिश्च तथा श्लोकाः विंशतिश्च तथा श्लोकाः सङ्ख्यातास्तत्त्वदर्शिना सङ्ख्यातास्तत्त्वदर्शिना तत्संवर्त तत्संवर्तमरुत्तीयम् Very short. यत्र Marutiyam. तत्संवर्तमरुत्तीयम् यत्राख्यानमनुत्तमम् सुवर्णकेशसम्प्राप्तिः जन्मचोक्तम् परीक्षितः दग्धस्यास्त्राग्निना पूर्वम् कृष्णात् सञ्जीवनम् पुनः चर्यायां हयमुत्सृष्टम् पाण्डवस्यानुगच्छतः तत्र तत्र च युद्धानि राजपुत्रैरमर्षणैः चित्राङ्गदायाः पुत्रेण पुत्रिकाया धनञ्जयः सङ्ग्रामे बभ्रुवाहेन संशयं चात्र दर्शितः अश्वमेधे महायज्ञे नकुलाख्यानमेव च इत्याश्वमेधिकं पर्व प्रोक्तमेतन्महाद्भुतम् अध्यायानां शतं चैव त्रयोऽध्यायाश्च कीर्तिताः त्रीणि श्लोकसहस्राणि तावन्त्येव शतानि च विंशतिश्च तथा श्लोकाः सङ्ख्यातास्तत्त्वदर्शिना Thank you. That's easy. So now begins the description of this 14th Parva called Ashwamedhika Parva. Huh? It relates the beautiful story of Samvarta and Marutta, the discovery of the treasures by the Pandavas. Then it describes the birth of Parikshit, who was burnt by the weapon of Ashwathama and therefore almost dead. But he was revived by Krishna. Arjuna's journey with the sacrificial horse let loose, and his fight with various chiefs and potentates who seized it in wrath, the encounter of Arjuna with the son of Chitrangada, and his great risk in the fight with Babhruvahana. Then follows the story of the mongoose in the horse sacrifice. This is described
the wonderful Parva called Ashwamedhika. Its number of chapters is 103. Underline that number. The number of shlokas composed by the greatly wise Rishi is 3320. Underline it. तत्संवर्तमरुत्तीयं यत्राख्यानमनुत्तमं सुवर्णकोशसम्प्राप्तिः जन्मचोक्तं परीक्षितः दग्धस्यास्त्राग्निना पूर्वं तृष्णात् सञ्जीवनं पुनः चर्यायाः यमत्सृष्टं पाण्डवस्यानुगच्छतः तत्र तत्र च युद्धानि राजपुत्रैरमर्षणैः चित्राङ्गदायाः पुत्रेण पुत्रिकाया धनञ्जयः सङ्ग्रामे बभ्रुवाहेन संशयं चात्र दर्शितः अश्वमेधे महायज्ञे नकुलाख्यानमेव च इत्याश्वमेधिकं पर्व प्रोक्तमेतन्महाद्भुतम् अध्यायानां शतं चैव त्रयोऽध्यायाश्च कीर्तिताः त्रीणि श्लोकसहस्राणि तावन्त्येव शतानि च विंशतिश्च तथा श्लोकाः सङ्ख्यातास्तत्त्वदर्शिना लताजी ततस्त्वाश्रमवासाख्यम् ततस्त्वाश्रमवासाख्यम् पर्व पञ्चदशं स्मृतम् पर्व पञ्चदशं स्मृतम् यत्र राज्यं समुत्सृज्य यत्र राज्यं समुत्सृज्य गान्धार्या सहितो नृपः गान्धार्या सहितो नृपः धृतराष्ट्रोश्रमपदम् विदुरश्च जगामः विदुरश्च जगामः यन्दृष्ट्वा प्रस्थितं साध्वी यन्दृष्ट्वा प्रस्थितं साध्वी पृथाप्यनुययौ तदा पृथाप्यनुययौ तदा पुत्रराज्यं परित्यज्य पुत्रराज्यं परित्यज्य गुरुशुश्रूषणे रता गुरुशुश्रूषणे रता यत्र राजा हतान् पुत्रान् यत्र राजा हतान् पुत्रान् पौत्रानन्यांश्च पार्थिवान् पौत्रानन्यांश्च पार्थिवान् लोकान्तरगतान् वीरान् लोकान्तरगतान् वीरान् अपश्यत् पुनरागतान् अपश्यत् पुनरागतान् ऋषेः प्रसादात् कृष्णस्य ऋषेः प्रसादात् कृष्णस्य दृष्ट्वाश्चर्यमनुत्तमम् दृष्ट्वाश्चर्यमनुत्तमम् त्यक्त्वा शोकं सदारश्च त्यक्त्वा शोकं सदारश्च सिद्धिं परमिकां गतः सिद्धिं परमिकां गतः यत्र धर्मो समाश्रित्य यत्र धर्मं समाश्रित्य विदुरः सुगतिं गतः विदुरः सुगतिं गतः सञ्जयश्च सहामात्यः सञ्जयश्च सहामात्यः विद्वान् गावल्गणिर्वशी विद्वान् गावल्गणिर्वशी ददर्श नारदं यत्र ददर्श नारदं यत्र धर्मराजो युधिष्ठिरः धर्मराजो युधिष्ठिरः नारदाच्चैव शुश्राव नारदाच्चैव शुश्राव वृष्णीनां कदनं महत्
वृष्णीनां कदनं महत् एतदाश्रमवासाख्यम् एतदाश्रमवासाख्यम् पर्वोक्तं महदद्भुतम् पर्वोत्तम महदद्भुतम् द्विचत्वारिंशदध्यायाः द्विचत्वारिंशदध्यायाः पर्वतैतदभिसङ्ख्यया पर्वैतदभिसङ्ख्यया पर्वैतद्भिस् पर्वैतद् no तदभि is it पर्वैतदभिसङ्ख्यया सहस्रमेकं श्लोकानाम् सहस्रमेकं श्लोकानां पञ्चश्लोकशतानि च पञ्चश्लोकशतानि च षडेव च तथा श्लोकाः षडेव च तथा श्लोकाः सङ्ख्यातास्तत्त्वदर्शिना सङ्ख्यातास्तत्त्वदर्शिना अतः परं निबोधेदम् अतः परन्निबोधेदम् कौसलं पर्वदारुणम् मौसलं पर्वदारुणम् Shall I start? Yes. ततस्त्वाश्रमवासाख्यं पर्व पञ्चदशं स्मृतं यत्र राजं समुत्सृज्य sorry Varshaji some tuition going on so a little bit okay I'll start again ततस्त्वाश्रमवासाख्यं पर्व पञ्चदशं स्मृतं यत्र राज्यं समुत्सृज्य गान्धार्या सहितो नृपः धृतराष्ट्रो श्रमपदं विदुरश्च जगामः यन्दृष्ट्वा प्रस्थितं साध्वी पृथाप्यनुययौ तदा पुत्रराज्यं परित्यज्य गुरुश्रूषणे रता यत्र राजा हतान् पुत्रान् पौत्रानन्यांश्च पार्थिवान् लोकान्तरगतान् वीरान् अपश्यत् पुनरागतान् ऋषेः प्रसादात् कृष्णस्य दृष्ट्वाश्चर्यमनुत्तमम् त्यक्त्वा शोकं सदारश्च सिद्धिं परमिकां गतः यत्र धर्मं समाश्रित्य विदुरः सुगतिं गतः सञ्जयश्च सहामात्यः विद्वान् गावल्गणिर्वशी ददर्श नारदं यत्र धर्मराजो युधिष्ठिरः नारदाच्चैव शुश्राव वृष्णीनां कदनं महत् एतदाश्रमवासाख्यं पर्वोत्तम महदद्भुतं द्विचत्वारिंशदध्यायाः पर्वैतदभिसङ्ख्यया सहस्रमेकं श्लोकानां पञ्चश्लोकशतानि च षडेव च तथा श्लोकाः सङ्ख्यातास्तत्त्वदर्शिना अतः परं निबोधेदम् मौसलं पर्वदारुणम्. Good. So now what happens? Then comes the 15th parva name, Ashrama Vasika. So underline 15th parva, underline Ashrama Vasika, in which abdicating the kingdom and accompanied by Gandhari and Vidura, the king Dhritarashtra went to the forest. Seeing this virtuous Pritha, that is Kunti, ever engaged in serving her superiors, left the kingdom for her sons and followed the old couple. His wonderful seeing of the spirits of the slain heroes through the favor of Vyasa.
On this, the old monarch abandoned his sorrow and acquired with his wife the highest fruits of his virtuous deeds. Vidura also attained to the highest state, having learned all virtue all his life. The learned son of Galvalgana, the wise and the learned Sanjaya also attained to the highest state. Then it relates the meeting of just King Yudhishthira with Narada. Yudhishthira heard from Narada the destruction of Vrishni race. Thus is described the wonderful parva called Ashramavasika. The number of chapters in it is 42. So underline the 42 number. And the number of shlokas composed by the great Rishi, learned in truth, is 1506. Underline 1506. Then is told the terrible Mausala Parva. ततस्त्वाश्रमवासाख्यं पर्व पञ्चदशं स्मृतं यत्र राज्यं समुत्सृज्य गान्धार्यो सहितो नृपः धृतराष्ट्रोश्रमपदं विदुरश्च जगामः यं दृष्ट्वा प्रस्थितं साध्वी पृथाप्यनुययौ तदा पुत्रराज्यं परित्यज्य गुरुशुश्रूषणे रता यत्र राजा हतान् पुत्रान् पौत्रानन्यांश्च पार्थिवान् लोकान्तरगतान् वीरान् अपश्यत् पुनरागतान् ऋषेः प्रसादात् कृष्णस्य दृष्ट्वाश्चर्यमनुत्तमम् त्यक्त्वा शोकं सदारश्च सिद्ध परमिकाङ्गतः यत्र धर्मं समाश्रित्य विदुरः सुगतिं गतः सञ्जयश्च सहामात्यः विद्वान् गावल्गणिर्वशी ददर्श नारदं यत्र धर्मराजो युधिष्ठिरः नारदाच्चैव शुश्राव वृष्णीनां कदनं महत् एतदाश्रमवासाख्यं पर्वोक्तं महदद्भुतं 24 पर्वैतदभिसङ्ख्यया सहस्रमेकं श्लोकानां पञ्चश्लोकशतानि च षडेव च तथा श्लोकाः सङ्ख्यातास्तत्त्वदर्शिना अतः परन्निबोधेदं मौसलं पर्वदारुणम् Continue. यत्र ते पुरुषव्याघ्राः यत्र ते पुरुषव्याघ्राः शस्त्रस्पर्शहतायुधी शस्त्रस्पर्शहतायुधी ब्रह्मदण्डविनिष्पिष्टाः ब्रह्मदण्डविनिष्पिष्टाः समीपे लवणाम्भसः समीपे लवणाम्भसः आपाने पानकलिता आपाने पानकलिता दैवेनाभिप्रचोदिताः दैवेनाभिप्रचोदिताः वर्जैः एरकारुपिभिर्वर्जैः एरकारूपिभिर्वर्जैः निजघ्नुरितरेतरम् निजघ्नुरितरेतरम् यत्र सर्वक्षयं कृत्वा यत्र सर्वक्षयं कृत्वा ताबुभौ रामकेशवौ ताबुभौ रामकेशवौ नातिचक्रामतुः कालम् नातिचक्रामतुः कालम् प्राप्तं सर्वहरं महत् प्राप्तं सर्वहरं महत् यत्रार्जुनो द्वारवतीम् यत्रार्जुनो द्वारवतीम् एत्यवृष्णिविना कृताम् एत्यवृष्णिविना कृतं नो एत्यवृष्णिविना कृताम् दृष्ट्वा विषादमगमत् दृष्ट्वा विषादमगमत् विषाद अगमत् पराञ्चार्तिन्नरर्षभः. Is this agamat? Yeah, Vishadam Agamat, when you say it will come, I just broke the word for you.
You have said, Okay. you have chanted correctly only. Okay. Ah, Then param chartin Ah. nararshabha. Paranchan, is it charti? Is there a ref? Chartin nararshabha. Okay. Paranchartin nararshabha. Sasamskritya narashreshtham. Sasamskritya narashreshtham. Matulam shaurimatmanaha. Matulam shaurimatmanaha. Dadarshayadu veeranam. Dadarshayadu veeranam. Apane vaishasam mahat. Apane vaishasam mahat. Shariram vasudevasya. Shariram vasudevasya. Ramasya cha mahatmanaha. Ramasya cha mahatmanaha. Samskaran Samskaran labhyama. lambha Samskaran labhyayama. Lambha. samskaral samskaran lambhayamasa. Samskaran lambhayamasa. Samskaral lambhayamasa. Yeah. Samskaran lambhayamasa. Vrushnīnāṃ ca pradhānataha. Vrushnīnāṃ ca pradhānataha. Savriddhabālamadāya. Savriddhabālamadāya. Dvāravatyāstato janam. Dvāravatyāstato janam. Tadarshāpadikashtāyām. Dadarshāpadikashtāyām. Gāndīvasya parābhavam. Gāndīvasya parābhavam. Sarveshāṃ chaiva divyānām. Sarveshāṃ chaiva divyānām. Astatranāmaprasannatāṃ. Astatranāma prasannatāṃ. 1 minute, I'm just counting the number of alphabets. 1, 2, 3, 4, 5, 6, 7, 8. 1, 2, 3, 4, 5, 6, 7, 8, 9. So we should not break over there. We should keep it together because the yati is getting broken. Anushtup Okay. Chanda is getting. So that whole thing we should do one. So Astatrana will not. Okay. Sarveshāṃ chaiva divyānāmastatranāmaprasannatāṃ. Sarveshāṃ chaiva divyānāmastatranāmaprasannatāṃ. Nāṣam vrishnikalatrāణāṃ. Nāṣam vrishnikalatrāణāṃ. Prabhāvānāmanityatāṃ. Prabhāvānāmanityatāṃ. Drishtva nirvedamāpannah. Drishtva nirvedamāpannah. Vyāsavākya prachoditah. Vyāsavākya prachoditah. Dharmarājam samāsādhya. Dharmarājam samāsādhya. Sannyāsam samarochayat. Sannyāsam samarochayat. Ityetan mausalam parva. Ityetan mausalam parva. Shodasham parikirtitam. Shodasham parikirtitam. Adhyāyaštau samakhyātāः. Adhyāyaštau samakhyātāः. Lokānāṃ ca shatatrayam.
श्लोकानां च शतत्रयम् लोकानां विंशतिश्चैव श्लोकानां विंशतिश्चैव ख्याता तत्त्वदर्शिना सङ्ख्याता तत्त्वदर्शिना महाप्रस्थानिकं तस्मात् महाप्रस्थानिकं तस्मात् ऊर्ध्वं सप्तदशं स्मृतम् ऊर्ध्वं सप्तदशं स्मृतम् That's the maximum I could squeeze it with so much extra time. And yet we have not finished the chapter. Another 32 to go, but it's okay. At least we have paused on some respectable number. We'll do till this. And we've completed that portion actually. So some extra verses have come. So that 16th Parva description, we stop at that. Then we have got 2 more Parvas description and the chapter finishes. Okay, so I'll continue. Yes. यत्र ते पुरुषव्याघ्राः शस्त्रस्पर्शहता युधि ब्रह्मदण्डविनिष्पिष्टाः समीपे लवणाम्भसः आपाने पानकलिता दैवेनाभिप्रचोदिताः I think we should do over there Visarga. Panakalitaha Visarga should happen. I didn't make a note of that. No, Okay. I didn't chant it that time. Just now when you chanted, it Okay. came to mind that there should be a Visarga. आपाने पानकलिताः दैवेनाभिप्रचोदिताः एरकारूपिभिर्वजैः Varjaihi. एरकारूपिभिर्वर्जैः निजघ्नुरितरेतरम् यत्र सर्वक्षयं कृत्वा तावुभौ रामकेशवौ नातिचक्रामतुः कालम् प्राप्तौ सर्वहरं महत् यत्रार्जुनो द्वारवतीम् एत्यवृष्णिविना दृष्ट्वा विषादमगमत्पराम् दृष्ट्वा विषादमगमत्पराम् दृष्ट्वा विषादमगमत् पराञ्चार्तिन्नरर्षभः. I wrote it, but I can't understand my own handwriting. दृष्ट्वा विषादमगमत् पराञ्चार्तिन्नरर्षभः ससंस्कृत्य नरश्रेष्ठं मातुलं शौरिमात्मनः ददर्श यदुवीराणाम् आपाने वैशसंमहत् शरीरं वासुदेवस्य रामस्य च महात्मनः संस्कारं लम्भयामास वृष्णीनां च प्रधानतः सवृद्धबालमादाय द्वारवत्यास्ततो जनम् ददर्शापदि कष्टायां गाण्डीवस्य पराभवम् सर्वेषां चैव दिव्यानाम् अस्त्राणामप्रसन्नताम् No, what is happening over there is actually a print mistake. That's why we are not getting. It is so Sarvesham Chaiva Divyanam. We'll break over there. And that Astrana is there, right? So it is a typo. Stranam aprasannatam. Astranam. Astra is the not us. So it is Astatranam written over there. So there is a typo. That's why we were not getting it.
Astranam aprasannata. So we can break the pada also, and it is fitting the chandas also, and the meaning is also now complete. Okay. Astatrana was not there. Astrana. So correct the typo over there. Oh, okay. So it is Sarveshan Chaiva Divyanam Astranam Aprasannatam Nasham Vrishnikalattranam Prabhavanam Anityatam Drishtva Nirvedamapannaha Vyasavakya Prachoditaha Dharmarajam Samasadya Sannyasam Samarochayat Vityettanmausalam Parva Shodasham Parikirtitam Adhyayashtau Samakhyataha Shlokanam cha Shatatrayam Shlokanam Vimshatischaiva Sankhyaتا Tattvadarshina Mahaprasthanikan Tasmat Urdhvam Saptadasham Smritam. Thank you, Lotaji. Taken a longer time, but it's okay. We'll quickly read it off. Okay, so now the description of this terrible Mausala Parva, the contents are coming now. It relates how, on account of Brahmana curse, when they were all deprived of their senses with the drink, those tigers of men belonging to Vrishni race, with many scars of battle on their bodies, slew one another on the shores of the salt sea with Eraka grass, which became deadly thunders in their hands. It then relates that Rama and Krishna, after destroying their race, did not rise superior to the way of all destroying time. Then is described the arrival of Arjuna, the foremost of men at Dwaraka, and his sorrow and affliction, seeing the city destitute of Vrishnis, performing the funeral ceremony of his maternal uncle Vasudeva, the foremost man of the Yadu dynasty. He saw the Yadu heroes lying dead where they had been drinking. He then performed the cremation ceremonies of all illustrious Krishna and Balarama and of other chief men of the Yadu race. Then is described the journey of Arjuna from Dwaraka with the women and children and old, and the decrepit and great calamity he met with on the way. He also saw the overthrow of his Gandiva. He also saw unpropitiousness of his celestial weapons, seeing that it was impossible to protect Yadu women. And seeing all this, he went to Yudhishthira by the advice of Vyasa and asked permission to adopt the life of an ascetic. Thus, he described the 16th Parva, underline, called Mausala Parva, underline. Its number of chapters is 8, underline 8, and number of shlokas composed by Vyasa, learned the truth, is 320, underline 320. And the next is Mahaprasthanika, the 17th Parva, which we'll see in our next class. Yatra te purushavyaghaha shastrasparshah tayudhi brahmadanda vinishpishtaha samipe lavanambhasaha apane panakalitaha daivena एरकारूपिभिर्वर्जैः निजघ्नुरितरेतरं यत्र सर्वक्षयं कृत्वा तावुभौ रामकेशवौ नातिचक्रामतुः कालं प्राप्तं सर्वहरं महत् यत्रार्जुनो द्वारवतीम् एत्यवृष्णिविना कृता दृष्ट्वा विषादमगमत् पराञ्चार्तिं नरर्षभः ससंस्कृत्य नरश्रेष्ठं मातुलं शौर्यमात्मनः प्रदर्शयदुवीराणाम् आपाने वैशसं महत् शरीरं वासुदेवस्य रामस्य च महात्मनः संस्कारं लम्भयामास वृष्णीनां च प्रधानतः स वृद्धबालमादाय द्वारवत्यास्ततो जनम् ददर्शापदि कष्टायां गाण्डीवस्य पराभवं सर्वेषां चैव दिव्यानाम् अस्त्राणामप्रसन्नतां नाशं वृष्णिकलत्राणां प्रभावानामनित्यता दृष्ट्वा निर्वेदमापन्नः व्यासवाक्यप्रचोदितः
धर्मराजं समासाद्य सन्न्यासं समरोचयत् इत्येतन्मौसलं पर्व षोडशं परिकीर्तितम् अध्यायाष्टौ समाख्याताः श्लोकानां च शतत्रयम् श्लोकानां विंशतिश्चैव सङ्ख्याता तत्त्वदर्शिना महाप्रस्थानिकं तस्मात् ऊर्ध्वं सप्तदशं स्मृतम्. Great. With his krupa, I think we have done maximum today. From 300, these were 62, and then before that, whatever 10, 12 verses, we've done good. Some 75 verses, 75 plus verses. Slowly, we should target 100 verses at least a week. We'll complete the second chapter in the next week. We'll enter into the third chapter, and slowly we'll get the hook of this. We are getting now the whole gist of Mahabharata, like how second chapter of Gita gives the entire gist of Gita. We learn everything. So this is like this. In the second chapter, a complete summary of the whole Mahabharata. So many characters, so many things, so many learnings, teachings, lessons, everything, whatever we see in the world, in our life, in our family, in our head, everything is there into this. So let's enjoy this. And bear with me, sometimes we are missing the classes. So sometimes when we get some opportunity to complete a topic, we'll compensate that. But now on, hopefully, there won't be any misses. We'll continue. And it should be regular at least for next 3-4 months with this Kripa. If you have any doubts, please do WhatsApp me. Let's end today's session. Om Purnamada Purnamidam Purnat Purnamudachyate Purnasya Purnamadaya Purnamevavashishyate Om Shanti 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 Harihi Om Shri Gurubhyo Namaha Harihi Om Shri Krishnarpanamastu. Hari Hari Om, Om. Navina. Hari Om, Thank you Varshati. for Thank you. Hari joining. Om. Hari Hari Om. Om. Hari Om Varshati. Varshati. Hari Om. Thank you. Thank you. Hari Namaste Om. ji. Thank Namaste. you. Thank you for joining. Hari Om. Thank you. Thank you, Zee. Hari Om. Thank you.